श्रीगणेशाय नमः। अथ पितृगाथा स्तोत्रम्। इमाश्च पितरो देवा गाथा गायन्ति योगिनः। पुरतो यदुसिंहस्य ह्यमोघस्य तपस्विनः। अपि नः स्वकुले कश्चित् विष्णुभक्तो भविष्यति। हरिमन्दिरकर्तायो भविष्यति शुचिव्रतः। अपि नः सन्ततौ जायेत् विष्णवालयविलेपनः। सम्मार्जनं वो धर्मात्मा करिष्यति च भक्तितः। अपि नः सन्ततौ जातो ध्वजं केशवमन्दिरे। दास्यते देवदेवाय दीपं पुष्पानुलेपनम्। अपि नः स्वकुले भूयात् एकादश्यां हि यो नरः। करिष्यति उपवासं च सर्वपातकहानिदम्। महापातकयुक्तो वा पातकी चोपपातकी। विमुक्तपापो भवति विष्णवा वशथ चित्रकृत्। श्रीपितृदेवार्पणमस्तु। इमाश्च पितरो देवा गाथा गायन्ति योगिनः। पुरतो यदुसिंहस्य ह्यमोघस्य तपस्विनः। अपि नः स्वकुले कश्चित् विष्णुभक्तो भविष्यति। हरिमन्दिरकर्तायो भविष्यति शुचिव्रतः। अपि नः सन्ततौ जायेत् विष्णवालयविलेपनः। सम्मार्जनं वो धर्मात्मा करिष्यति च भक्तितः। अपि नः सन्ततौ जातो ध्वजं केशवमन्दिरे। दास्यते देवदेवाय दीपं पुष्पानुलेपनम्। अपि नः स्वकुले भूयात् एकादश्यां हि यो नरः। करिष्यति उपवासं च सर्वपातकहानिदम्। महापातकयुक्तो वा पातकी चोपपातकी। विमुक्तपापो भवति विष्णवा वशथ चित्रकृत्। श्रीपितृदेवार्पणमस्तु। इमाश्च पितरो देवा गाथा गायन्ति योगिनः। पुरतो यदुसिंहस्य ह्यमोघस्य तपस्विनः। अपि नः स्वकुले कश्चित् विष्णुभक्तो भविष्यति। हरिमन्दिरकर्तायो भविष्यति शुचिव्रतः। अपि नः सन्ततौ जायेत् विष्णवालयविलेपनः। सम्मार्जनं वो धर्मात्मा करिष्यति च भक्तितः। अपि नः सन्ततौ जातो ध्वजं केशवमन्दिरे। दास्यते देवदेवाय दीपं पुष्पानुलेपनम्। अपि नः स्वकुले भूयात् एकादश्यां हि यो नरः। करिष्यति उपवासं च सर्वपातकहानिदम्। महापातकयुक्तो वा पातकी चोपपातकी। विमुक्तपापो भवति विष्णवा वशथ चित्रकृत्। श्रीपितृदेवार्पणमस्तु। इमाश्च पितरो देवा गाथा गायन्ति योगिनः। पुरतो यदुसिंहस्य ह्यमोघस्य तपस्विनः। अपि नः स्वकुले कश्चित् विष्णुभक्तो भविष्यति। हरिमन्दिरकर्तायो भविष्यति शुचिव्रतः। अपि नः सन्ततौ जायेत्
विष्णवालयविलेपनः सम्मार्जनं वो धर्मात्मा करिष्यति च भक्तितः अपि नः सन्ततौ जातो ध्वजं केशवमन्दिरे दास्यते देवदेवाय दीपं पुष्पानुलेपनम् अपि नः स्वकुले भूयात् एकादश्यां हि यो नरः करिष्यति उपवासं च सर्वपातकहानिदं महापातकयुक्तो वा पातकी चोपपातकी विमुक्तपापो भवति विष्णवावशथ चित्रकृत् श्रीपितृदेवार्पणमस्तु। इमाश्च पितरो देवा गाथा गायन्ति योगिनः पुरतो यदुसिंहस्य ह्यमोघस्य तपस्विनः अपि नः स्वकुले कश्चित् विष्णुभक्तो भविष्यति हरिमन्दिरकर्तायो भविष्यति शुचिव्रतः अपि नः सन्ततौ जायेत् विष्णवालयविलेपनः सम्मार्जनं वो धर्मात्मा करिष्यति च भक्तितः अपि नः सन्ततौ जातो ध्वजं केशवमन्दिरे दास्यते देवदेवाय दीपं पुष्पानुलेपनम् अपि नः स्वकुले भूयात् एकादश्यां हि यो नरः करिष्यति उपवासं च सर्वपातकहानिदं महापातकयुक्तो वा पातकी चोपपातकी विमुक्तपापो भवति विष्णवावशथ चित्रकृत् श्रीपितृदेवार्पणमस्तु। इमाश्च पितरो देवा गाथा गायन्ति योगिनः पुरतो यदुसिंहस्य ह्यमोघस्य तपस्विनः अपि नः स्वकुले कश्चित् विष्णुभक्तो भविष्यति हरिमन्दिरकर्तायो भविष्यति शुचिव्रतः अपि नः सन्ततौ जायेत् विष्णवालयविलेपनः सम्मार्जनं वो धर्मात्मा करिष्यति च भक्तितः अपि नः सन्ततौ जातो ध्वजं केशवमन्दिरे दास्यते देवदेवाय दीपं पुष्पानुलेपनम् अपि नः स्वकुले भूयात् एकादश्यां हि यो नरः करिष्यति उपवासं च सर्वपातकहानिदं महापातकयुक्तो वा पातकी चोपपातकी विमुक्तपापो भवति विष्णवावशथ चित्रकृत् श्रीपितृदेवार्पणमस्तु। इमाश्च पितरो देवा गाथा गायन्ति योगिनः पुरतो यदुसिंहस्य ह्यमोघस्य तपस्विनः अपि नः स्वकुले कश्चित् विष्णुभक्तो भविष्यति हरिमन्दिरकर्तायो भविष्यति शुचिव्रतः अपि नः सन्ततौ जायेत् विष्णवालयविलेपनः सम्मार्जनं वो धर्मात्मा करिष्यति च भक्तितः अपि नः सन्ततौ जातो ध्वजं केशवमन्दिरे दास्यते देवदेवाय दीपं पुष्पानुलेपनम् अपि नः स्वकुले भूयात् एकादश्यां हि यो नरः करिष्यति उपवासं च सर्वपातकहानिदं
महापातकयुक्तो वा पातकी चोपपातकी विमुक्तपापो भवति विष्णवावशथ चित्रकृत् श्रीपितृदेवार्पणमस्तु। इमाश्च पितरो देवा गाथा गायन्ति योगिनः पुरतो यदुसिंहस्य ह्यमोघस्य तपस्विनः अपि नः स्वकुले कश्चित् विष्णुभक्तो भविष्यति हरिमन्दिरकर्तायो भविष्यति शुचिव्रतः अपि नः सन्ततौ जायेत् विष्णवालयविलेपनः सम्मार्जनं वो धर्मात्मा करिष्यति च भक्तितः अपि नः सन्ततौ जातो ध्वजं केशवमन्दिरे दास्यते देवदेवाय दीपं पुष्पानुलेपनम् अपि नः स्वकुले भूयात् एकादश्यां हि यो नरः करिष्यति उपवासं च सर्वपातकहानिदं महापातकयुक्तो वा पातकी चोपपातकी विमुक्तपापो भवति विष्णवावशथ चित्रकृत् श्रीपितृदेवार्पणमस्तु। इमाश्च पितरो देवा गाथा गायन्ति योगिनः पुरतो यदुसिंहस्य ह्यमोघस्य तपस्विनः अपि नः स्वकुले कश्चित् विष्णुभक्तो भविष्यति हरिमन्दिरकर्तायो भविष्यति शुचिव्रतः अपि नः सन्ततौ जायेत् विष्णवालयविलेपनः सम्मार्जनं वो धर्मात्मा करिष्यति च भक्तितः अपि नः सन्ततौ जातो ध्वजं केशवमन्दिरे दास्यते देवदेवाय दीपं पुष्पानुलेपनम् अपि नः स्वकुले भूयात् एकादश्यां हि यो नरः करिष्यति उपवासं च सर्वपातकहानिदं महापातकयुक्तो वा पातकी चोपपातकी विमुक्तपापो भवति विष्णवावशथ चित्रकृत् श्रीपितृदेवार्पणमस्तु। इमाश्च पितरो देवा गाथा गायन्ति योगिनः पुरतो यदुसिंहस्य ह्यमोघस्य तपस्विनः अपि नः स्वकुले कश्चित् विष्णुभक्तो भविष्यति हरिमन्दिरकर्तायो भविष्यति शुचिव्रतः अपि नः सन्ततौ जायेत् विष्णवालयविलेपनः सम्मार्जनं वो धर्मात्मा करिष्यति च भक्तितः अपि नः सन्ततौ जातो ध्वजं केशवमन्दिरे दास्यते देवदेवाय दीपं पुष्पानुलेपनम् अपि नः स्वकुले भूयात् एकादश्यां हि यो नरः करिष्यति उपवासं च सर्वपातकहानिदं महापातकयुक्तो वा पातकी चोपपातकी विमुक्तपापो भवति विष्णवावशथ चित्रकृत् श्रीपितृदेवार्पणमस्तु। इमाश्च पितरो देवा गाथा गायन्ति योगिनः पुरतो यदुसिंहस्य ह्यमोघस्य तपस्विनः अपि नः स्वकुले कश्चित् विष्णुभक्तो भविष्यति
हरिमन्दिरकर्तायो भविष्यति शुचिव्रतः अपि नः सन्ततौ जायेत् विष्णवालयविलेपनः सम्मार्जनं वो धर्मात्मा करिष्यति च भक्तितः अपि नः सन्ततौ जातो ध्वजं केशवमन्दिरे दास्यते देवदेवाय दीपं पुष्पानुलेपनम् अपि नः स्वकुले भूयात् एकादश्यां हि यो नरः करिष्यति उपवासं च सर्वपातकहानिदं महापातकयुक्तो वा पातकी चोपपातकी विमुक्तपापो भवति विष्णवावशथ चित्रकृत् श्रीपितृदेवार्पणमस्तु। इमाश्च पितरो देवा गाथा गायन्ति योगिनः पुरतो यदुसिंहस्य ह्यमोघस्य तपस्विनः अपि नः स्वकुले कश्चित् विष्णुभक्तो भविष्यति हरिमन्दिरकर्तायो भविष्यति शुचिव्रतः अपि नः सन्ततौ जायेत् विष्णवालयविलेपनः सम्मार्जनं वो धर्मात्मा करिष्यति च भक्तितः अपि नः सन्ततौ जातो ध्वजं केशवमन्दिरे दास्यते देवदेवाय दीपं पुष्पानुलेपनम् अपि नः स्वकुले भूयात् एकादश्यां हि यो नरः करिष्यति उपवासं च सर्वपातकहानिदं महापातकयुक्तो वा पातकी चोपपातकी विमुक्तपापो भवति विष्णवावशथ चित्रकृत् श्रीपितृदेवार्पणमस्तु। इमाश्च पितरो देवा गाथा गायन्ति योगिनः पुरतो यदुसिंहस्य ह्यमोघस्य तपस्विनः अपि नः स्वकुले कश्चित् विष्णुभक्तो भविष्यति हरिमन्दिरकर्तायो भविष्यति शुचिव्रतः अपि नः सन्ततौ जायेत् विष्णवालयविलेपनः सम्मार्जनं वो धर्मात्मा करिष्यति च भक्तितः अपि नः सन्ततौ जातो ध्वजं केशवमन्दिरे दास्यते देवदेवाय दीपं पुष्पानुलेपनम् अपि नः स्वकुले भूयात् एकादश्यां हि यो नरः करिष्यति उपवासं च सर्वपातकहानिदं महापातकयुक्तो वा पातकी चोपपातकी विमुक्तपापो भवति विष्णवावशथ चित्रकृत् श्रीपितृदेवार्पणमस्तु। इमाश्च पितरो देवा गाथा गायन्ति योगिनः पुरतो यदुसिंहस्य ह्यमोघस्य तपस्विनः अपि नः स्वकुले कश्चित् विष्णुभक्तो भविष्यति हरिमन्दिरकर्तायो भविष्यति शुचिव्रतः अपि नः सन्ततौ जायेत् विष्णवालयविलेपनः सम्मार्जनं वो धर्मात्मा करिष्यति च भक्तितः अपि नः सन्ततौ जातो ध्वजं केशवमन्दिरे दास्यते देवदेवाय दीपं पुष्पानुलेपनम् अपि नः स्वकुले भूयात्
एकादश्यां हि यो नरः करिष्यति उपवासं च सर्वपातकहानिदं महापातकयुक्तो वा पातकी चोपपातकी विमुक्तपापो भवति विष्णवावशथ चित्रकृत् श्रीपितृदेवार्पणमस्तु। इमाश्च पितरो देवा गाथा गायन्ति योगिनः पुरतो यदुसिंहस्य ह्यमोघस्य तपस्विनः अपि नः स्वकुले कश्चित् विष्णुभक्तो भविष्यति हरिमन्दिरकर्तायो भविष्यति शुचिव्रतः अपि नः सन्ततौ जायेत् विष्णवालयविलेपनः सम्मार्जनं वो धर्मात्मा करिष्यति च भक्तितः अपि नः सन्ततौ जातो ध्वजं केशवमन्दिरे दास्यते देवदेवाय दीपं पुष्पानुलेपनम् अपि नः स्वकुले भूयात् एकादश्यां हि यो नरः करिष्यति उपवासं च सर्वपातकहानिदं महापातकयुक्तो वा पातकी चोपपातकी विमुक्तपापो भवति विष्णवावशथ चित्रकृत् श्रीपितृदेवार्पणमस्तु। इमाश्च पितरो देवा गाथा गायन्ति योगिनः पुरतो यदुसिंहस्य ह्यमोघस्य तपस्विनः अपि नः स्वकुले कश्चित् विष्णुभक्तो भविष्यति हरिमन्दिरकर्तायो भविष्यति शुचिव्रतः अपि नः सन्ततौ जायेत् विष्णवालयविलेपनः सम्मार्जनं वो धर्मात्मा करिष्यति च भक्तितः अपि नः सन्ततौ जातो ध्वजं केशवमन्दिरे दास्यते देवदेवाय दीपं पुष्पानुलेपनम् अपि नः स्वकुले भूयात् एकादश्यां हि यो नरः करिष्यति उपवासं च सर्वपातकहानिदं महापातकयुक्तो वा पातकी चोपपातकी विमुक्तपापो भवति विष्णवावशथ चित्रकृत् श्रीपितृदेवार्पणमस्तु। इमाश्च पितरो देवा गाथा गायन्ति योगिनः पुरतो यदुसिंहस्य ह्यमोघस्य तपस्विनः अपि नः स्वकुले कश्चित् विष्णुभक्तो भविष्यति हरिमन्दिरकर्तायो भविष्यति शुचिव्रतः अपि नः सन्ततौ जायेत् विष्णवालयविलेपनः सम्मार्जनं वो धर्मात्मा करिष्यति च भक्तितः अपि नः सन्ततौ जातो ध्वजं केशवमन्दिरे दास्यते देवदेवाय दीपं पुष्पानुलेपनम् अपि नः स्वकुले भूयात् एकादश्यां हि यो नरः करिष्यति उपवासं च सर्वपातकहानिदं महापातकयुक्तो वा पातकी चोपपातकी विमुक्तपापो भवति विष्णवावशथ चित्रकृत् श्रीपितृदेवार्पणमस्तु। इमाश्च पितरो देवा गाथा गायन्ति योगिनः पुरतो यदुसिंहस्य
ह्यमोघस्य तपस्विनः अपि नः स्वकुले कश्चित् विष्णुभक्तो भविष्यति हरिमन्दिरकर्तायो भविष्यति शुचिव्रतः अपि नः सन्ततौ जायेत् विष्णवालयविलेपनः सम्मार्जनं वो धर्मात्मा करिष्यति च भक्तितः अपि नः सन्ततौ जातो ध्वजं केशवमन्दिरे दास्यते देवदेवाय दीपं पुष्पानुलेपनम् अपि नः स्वकुले भूयात् एकादश्यां हि यो नरः करिष्यति उपवासं च सर्वपातकहानिदं महापातकयुक्तो वा पातकी चोपपातकी विमुक्तपापो भवति विष्णवा वशथ चित्रकृत् श्रीपितृदेवार्पणमस्तु। इमाश्च पितरो देवा गाथा गायन्ति योगिनः पुरतो यदुसिंहस्य ह्यमोघस्य तपस्विनः अपि नः स्वकुले कश्चित् विष्णुभक्तो भविष्यति हरिमन्दिरकर्तायो भविष्यति शुचिव्रतः अपि नः सन्ततौ जायेत् विष्णवालयविलेपनः सम्मार्जनं वो धर्मात्मा करिष्यति च भक्तितः अपि नः सन्ततौ जातो ध्वजं केशवमन्दिरे दास्यते देवदेवाय दीपं पुष्पानुलेपनम् अपि नः स्वकुले भूयात् एकादश्यां हि यो नरः करिष्यति उपवासं च सर्वपातकहानिदं महापातकयुक्तो वा पातकी चोपपातकी विमुक्तपापो भवति विष्णवा वशथ चित्रकृत् श्रीपितृदेवार्पणमस्तु। इमाश्च पितरो देवा गाथा गायन्ति योगिनः पुरतो यदुसिंहस्य ह्यमोघस्य तपस्विनः अपि नः स्वकुले कश्चित् विष्णुभक्तो भविष्यति हरिमन्दिरकर्तायो भविष्यति शुचिव्रतः अपि नः सन्ततौ जायेत् विष्णवालयविलेपनः सम्मार्जनं वो धर्मात्मा करिष्यति च भक्तितः अपि नः सन्ततौ जातो ध्वजं केशवमन्दिरे दास्यते देवदेवाय दीपं पुष्पानुलेपनम् अपि नः स्वकुले भूयात् एकादश्यां हि यो नरः करिष्यति उपवासं च सर्वपातकहानिदं महापातकयुक्तो वा पातकी चोपपातकी विमुक्तपापो भवति विष्णवा वशथ चित्रकृत् श्रीपितृदेवार्पणमस्तु। इमाश्च पितरो देवा गाथा गायन्ति योगिनः पुरतो यदुसिंहस्य ह्यमोघस्य तपस्विनः अपि नः स्वकुले कश्चित् विष्णुभक्तो भविष्यति हरिमन्दिरकर्तायो भविष्यति शुचिव्रतः अपि नः सन्ततौ जायेत् विष्णवालयविलेपनः सम्मार्जनं वो धर्मात्मा करिष्यति च भक्तितः अपि नः सन्ततौ जातो ध्वजं केशवमन्दिरे
दास्यते देवदेवाय दीपं पुष्पानुलेपनम् अपि नः स्वकुले भूयात् एकादश्यां हि यो नरः करिष्यति उपवासं च सर्वपातकहानिदं महापातकयुक्तो वा पातकी चोपपातकी विमुक्तपापो भवति विष्णवावशथ चित्रकृत् श्रीपितृदेवार्पणमस्तु।